इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधिः झाः। आदौ मुख्याः वार्ताः। संसद सदनद्वयस्य उपवेशनम् अनिश्चितकालाय स्थगितम्। प्रावृट् सत्रे 12 विधेयकानि पारितानि। विपक्षानां कोलाहलेन लोकसभायाः कार्यसाधकता केवलं 29% एवावशिष्टा। संसदा खनिज विकासः नियमः च संशोधन विधेयकं 2026 पारितम्। अनेन खनन क्षेत्रम् अधिकं कार्यदक्षं तथा निवेशकानाम् अनुकूलं भविष्यति। अद्य नवदेहल्यां राष्ट्रपति पदासीना द्रौपदी मुर्मुः कला साधकेभ्यः प्रतिष्ठितं संगीत नाटक अकादमी सम्माननं व्यतरत्। चीन रूस देशौ भारतस्य ब्रिक्स अध्यक्षतां प्रत्यभिनन्दताम्, स्वकीय समर्थनं च पुनः प्राकटयताम्। अपि च भारतस्य स्वतन्त्रता दिवसस्य सम्मानार्थम् अमेरिका देशस्य अनेकैः राज्यैः अगस्त 15 दिनाङ्कः भारत दिवसः इति रूपेण उद्घोषितः। अथ वार्ताः विस्तरेण। संसदः उभे सदने अनिश्चितकालाय स्थगिते। गतमासस्य 20 दिनाङ्के आरब्धस्य संसदः प्रावृट् सत्रम् अद्य 25 दिनेषु आहत्य 29 उपवेशनानन्तरं समाप्तम्। प्रावृट् सत्रे राष्ट्रिय महत्वयुतं समेत्य अनेकानि विधेयकानि पारितानि। एतेषु लोक परीक्षा अनुचित असाधारण निवारण संशोधन विधेयकम्, 2026 राष्ट्रिय सम्मान अपमान निवारण संशोधन विधेयकम्, न्यायाधिकरण परिष्कार विधेयकम्, कर विषयकानां तथा अन्येषां विधीनां संशोधन विधेयकम्, राष्ट्रिय सहकारी विकास निगम संशोधन विधेयकम्, अथ केरल नाम परिवर्तन विधेयकम् 2026 इत्येतानि विधेयकानि सम्मिलितानि सन्ति। संसदा वैदेशिक अंशदान विनियमन संशोधन विधेयकम् 2026 इत्यपि परीक्षणाय संयुक्त संसदीय समित्यै प्रेषितम्। यद्यपि सत्रावधौ नीट प्रश्नपत्रस्य गोप्यता भंगम् आलक्ष्य विरोध प्रदर्शनं कुर्वतां छात्राणां विरुद्धं कथितारक्षक कार्यं तथा अयोध्या राममन्दिरस्य दानराशौ कथिता नियमितता इत्यादयः विषयान् आधृत्य पुनः व्यवधानानि अपि अभवन्। छात्र सम्बद्धेषु विषयेषु विस्तृत चर्चायै प्रशासनेन पुनः आश्वासनान्यपि प्रदत्तानि। तथापि विपक्षेण स्वविरोधः निरन्तरं प्रदर्शितः। अथ सदनस्य कार्याचरणं बाधितम्। समापन भाषणे राज्यसभायाः सभापतिः सीपी राधाकृष्णन् सदने वारं जायमानेषु व्यवधानेषु चिन्तां प्रकटितवान्। सः उक्तवान् यत् सदने सदस्येभ्यः स्वमतं प्रकटयितुं पर्याप्तः अवसरः उपलब्धः, परन्तु सदस्याः जनानां स्वरं स्थापयितुम् उपलब्धानाम् अवसराणां पूर्णतया उपयोगं नैव कुर्वन्ति। राधाकृष्णन् संसूचितवान् यत् सदनं केवलं 37 होराः 49 निमेषाः यावत् अचलत्, येन सदनस्य कार्यक्षमता 1.7% यावत् आसीत्। केन्द्रीय संसदीय कार्यमन्त्री किरेन रिजिजुः विपक्षं संसदः चर्चाभ्यः पलायते इति आरोपितवान्। यद्यपि प्रशासनं चर्चायै सज्जमासीत्, सः उक्तवान् यत् विपक्षी सांसदानाम् आचरणं लोकतन्त्राय, विशेषतः संसदीय लोकतन्त्राय उचितं नास्ति। नवदेहल्यां वार्ताहर सम्मेलनं सम्बोधयन् श्री रिजिजुः उक्तवान् यत् संसद चर्चा विचार विनिमय विधि निर्माण कार्याणां कृते अस्ति, किन्तु निरन्तर जायमानेभ्यः कोलाहल विरोध प्रदर्शनेभ्यश्च सदनस्य कार्यं प्रभावितम् अभवत्। श्री रिजिजुः अवोचत् यत् प्रावृट् सत्रावधौ 12 विधेयकानि पारितानि, किन्तु उभयोः सदनयोः केवलमेकस्मिन् विधेयके चर्चा अभवत्। अस्मिन् सत्रे लोकसभायां सदनस्य कार्यक्षमता 29% यावत्, राज्यसभायां च 39% यावदेवासीत्।
टोटल 12 बिल पास किए हैं और चर्चा की दृष्टि से हम खुश नहीं है क्योंकि अपोजिशन ने ठीक से चर्चा करने नहीं दिया, विशेष करके लोकसभा में, लेकिन बिजनेस अच्छा हुआ है। अभी लगभग 3 दशक का मेरा एक्सपीरियंस होने वाले हैं, तो पहली बार ये दृश्य देखने को मिला कि सरकार खुद कह रहे हैं कि हम डिस्कशन चाहते हैं और अपोजिशन बहाना बना करके डिस्कशन से भाग रहे हैं। तो ये लोकतंत्र के लिए, विशेष करके संसदीय लोकतंत्र के लिए ठीक नहीं है। संसदा खनिज विकासः नियमः च संशोधन विधेयकं 2026 पारितम्। अद्य राज्यसभा अपि अस्य विधेयकस्य पारणम् अकरोत्। 11 वादने सदनस्य उपवेशनानन्तरं केन्द्रीय कृष्णांगार खनिज मन्त्री जी किशन रेड्डी इत्यनेन खनिज विकासः नियमः च अधिनियमस्य अग्रिम संशोधनाय इदं विधेयकम् उपस्थापितम्। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। राष्ट्रपति पदासीना द्रौपदी मुर्मुः अद्य नवदेहल्याम् आयोजिते विशेषे सम्मान समारोहे 2024 अथ 2025 चेत्येतयोः वर्षयोः संगीत नाटक अकादमी इति संस्थायाः सर्वोच्च सम्माननं पुरस्कारान् च शताधिकेभ्यः कलाविद्भ्यः प्रदत्तवती। एते पुरस्काराः भारतस्य प्रदर्शन कलासु उत्कृष्टं निरन्तरं च योगदानम् अभिनन्दति। एतेषु संगीतं, नृत्यं, नाट्यं, लोककलाः, जनजातीय कलाः, पुत्तलिकी कला, पारम्परिक नाट्यम् अथ अन्ये सम्बद्धाः कलाविधयः च सम्मिलिताः सन्ति। अस्मिन् अवसरे राष्ट्रपति अवोचत् यत् पुरस्कारालंकृताः कलाकाराः आधुनिक भारतस्य प्रतिभायाः समर्पणस्य च प्रतिनिधयः सन्ति। जो कलाकार आज सम्मानित हुए हैं वे मिलकर भारत का एक सांस्कृतिक मानचित्र प्रस्तुत करते हैं। ऐसा मानचित्र जिसमें इस देश की मिट्टी से उपजे कथाएं और गीत जुड़े, विविधता से भरी इस धरती के नृत्य और उत्सव समाया हुआ है। इसकी भाषा बोलियों की सदियों से बनती आ रही संस्कृतियों की वही बसी हुई है। चीन रूस देशाभ्याम् अस्मिन् वर्षे ब्रिक्स समूहस्य अध्यक्षतां कुर्वते भारतदेशाय स्वकीयं पूर्ण समर्थनं प्रदत्तम्। नवदिल्ल्याम् आयोजितायां गोलमेज चर्चायां चीनस्य राजदूतः शू फेइहोंग अथ च रूसस्य प्रतिनिधिः रोमन बाबुश्किन इत्येतौ भागम् अगृह्णीताम्। अस्मिन् वर्षे भारतस्य अध्यक्षतायाः मुख्य विषयाः सुदृढता, नवोन्मेषः, सहयोगः, सतताश्च चेत्यादयः भविष्यन्ति। अमेरिकादेशस्य बहूनि राज्यानि अगस्त मासस्य 15 दिनाङ्कम् इंडिया डे इति रूपेण आचरितुं विशेष घोषणाः कुर्वन्ति। अनेन भारतस्य स्वतन्त्रतायाः, समृद्ध न्यासस्य विविधतायाः अथ च अमेरिकी समाजे भारतीय अमेरिकी समुदायस्य वर्धमान योगदानस्य उत्सवः आचर्यते। न्यूयॉर्क, न्यूजर्सी राज्यानाम् अनन्तरं डेलावेयर राज्यम् अस्यां श्रृंखलायां नवीनतमं स्थानं भजते। डेलावेयर राज्यस्य राज्यपालः मैथ्यू मायरः एतस्मिन् घोषणापत्रे हस्ताक्षरं विधाय राज्यस्य सर्वान् नागरिकान् उत्साहपूर्वकं भारत दिवसम् आचरितुं सोत्साहम् आह्वानम् अकरोत्। केन्द्रीय गृहमन्त्री अमित शाहः अद्य समाजोद्धारक अहिल्याबाई होलकर इत्यस्याः पुण्यतिथौ तस्यै श्रद्धाञ्जलिम् अर्पितवान्। सामाजिक सञ्चारपटले प्रकाशिते एकस्मिन् सन्देशे श्रीशाहः उक्तवान् यत् अहिल्याबाई होलकर महिलानां शिक्षायाः, विधवा पुनर्विवाहस्य च प्रोत्साहनद्वारा महिलानां सशक्तीकरणे सा अनन्यं योगदानं प्रदत्तवती। सा लोककल्याणाय, न्यायस्य च कृते, सुशासनस्य च कृते आदर्शं स्थापितवती। अस्मिन् अवसरे रक्षामन्त्री राजनाथ सिंहः अवोचत् यत् अहिल्याबाई होलकर जनकेन्द्रित शासनस्य असाधारणोद्धारणम् उपस्थापितवती। इति वार्ताः।